जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः। सर्गः 62 श्लोक नंबर 1। अथ द्विषष्टितमः सर्गः। तानुवाच हरिश्रेष्ठो हनूमान् वानरर्षभः अव्यग्रमनसो यूयं मधुसेवत वानराः अहमावर्जयिष्यामि युष्माकं परिपन्थिनः। श्रुत्वा हनुमतो वाक्यं हरीणां प्रवरोऽङ्गदः प्रत्युवाच प्रसन्नात्मा पिबन्तु हरयो मधु अवश्यं कृतकार्यस्य वाक्यं हनुमतो मया अकार्यमपि कर्तव्यं किमङ्गं पुनरीदृशम्। अङ्गदस्य मुखात् श्रुत्वा वचनं वानरर्षभाः साधु साध्विति संहृष्टा वानरः प्रत्यपूजयन् पूजयित्वाङ्गदं सर्वे वानरा वानरर्षभम् जग्मुर्मधुवनं यत्र नदी वेग इव द्रुमम् ते प्रवृष्टा मधुवनं पालानाक्रम्य शक्तितः अतिसर्गाच्च पटवो दृष्ट्वा श्रुत्वा च मैथिलीं पपुः सर्वे मधुतदा रसवत्फलमाददुः उत्पत्य च ततः सर्वे वनपालान् समागतान् ते ताडयन्तः शतशः सक्ता मधुवने तदा मधूनि द्रोणमात्राणि बाहुभिः परिगृह्यते पिबन्ति कपयः केचित् सङ्घर्षस्तत्र हृष्टवत् घ्नन्ति स्म सहिताः सर्वे भक्षयन्ति तथा परे केचित् पीत्वा पविध्यन्ति मधूनि मधुपिङ्गलाः मधुच्छिष्टेन केचिच्च जघ्नुरन्योन्यमुत्कटाः अपरे वृक्षमूलेषु शाखागृह्य व्यवस्थिताः अत्यर्थञ्च मदग्लानाः पर्णान्यास्तीर्य शेरते उन्मत्तवेगाः प्लवगा मधुमत्ताश्च हृष्टवत् क्षिपन्त्यपि तदान्योन्यं स्खलन्ति च तथा परे केचित् क्ष्वेडान् प्रकुर्वन्ति केचित् पूजन्ति हृष्टवत् हरयो मधुना मत्ताः केचित् सुप्ता महीतले दृष्टाः केचित् हसन्त्यन्ये केचित् कुर्वन्ति चेतरत् कृत्वा केचित् वदन्त्यन्ये केचित् बुध्यन्ति चेतरत् येऽप्यत्र मधुपाला स्युः प्रेष्या दधिमुखस्य तु ते पितैर्वानरैर्भीमैः प्रतिषिद्धा दिशो गताः जानुभ्यश्च प्रघृष्टाश्च देवमार्गं च दर्शिताः अब्रुवन् परमोद्विग्ना गत्वा दधिमुखं वचः हनूमता दत्तवरैर्हतं मधुवनं बलात् वयं च जानुभीर्घृष्टा देवमार्गं च दर्शिताः तदा दधिमुखः क्रुद्धो वनपस्तत्र वानरः हतं मधुवनं श्रुत्वा सान्त्वयामास तान् हरीन् एता गच्छत गच्छामो वानरानतिदर्पितान् बलेनावारयिष्यामि प्रभुञ्जानान् मधुत्तमम् श्रुत्वा दधिमुखस्येदं वचनं वानरर्षभाः पुनर्वीरा मधुवनं तेनैव सहिता ययुः मध्ये चैषां दधिमुखः सुप्रगृह्य महातरुं
समभ्यधावन् वेगेन सर्वे ते च प्लवङ्गमाः। ते शिलाः पादपांश्चैव पाषाणामपि वानराः गृहीत्वाभ्यागमनं क्रुद्धा यत्र ते कपिकुञ्जराः। बलान्निवारयन्तश्च आसेदुर्हरयो हरीन् सन्दष्टौष्ठपुटाः क्रुद्धा भर्त्सयन्तो मुहुर्मुहुः। अथ दृष्ट्वा दधिमुखं क्रुद्धं वानरपुङ्गवाः अभ्यधावन्त वेगेन हनुमत्प्रमुखास्तदा। सवृक्षं तं महाबाहोमापतन्तं महाबलं वेगवन्तं विजग्राह बाहुभ्यां कुपितोऽङ्गदः। मदान्धो न कृपां चक्रे आर्यकोऽयं ममेति सः अथैनं निष्पिपेशाशु वेगेन वसुधातले। स भग्नबाहुरुमुखो विह्वलः शोणितोक्षितः प्रमुमोह महावीरो मुहूर्तं कपिकुञ्जरः। स कथञ्चिद् विमुक्तैस्तैर्वानरैर्वानरर्षभः उवाचैकान्तमागत्य स्वान् भृत्यान् समुपागतान्। एता गच्छत गच्छामो भर्तानो यत्र वानरः सुग्रीवो विपुलग्रीवः सह रामेण तिष्ठति। सर्वं चैवाङ्गदे दोषं श्रावयिष्याम पार्थिवे अमर्षीवचनं श्रुत्वा घातयिष्यति वानरान्। इष्टं मधुवनं ह्येतत् सुग्रीवस्य महात्मनः पितृपैतामहं दिव्यं देवैरपि दुरासदम्। स वानराणिमान् सर्वान् मधुलुब्धान् गतायुषः घातयिष्यति दण्डेन सुग्रीवः सुहृज्जनान्। वध्याहेते दुरात्मानो नृपान्यापरिपन्थिनः अमर्षप्रभवो रोषः सफलो मे भविष्यति। एवमुत्पादधिमुखो वनपालान् महाबलः जगाम सहसोत्पत्य वनपालैः समन्वितः। निमेषान्तरमात्रेण स हि प्राप्तो वनालयः सहस्रांशुसुतो धीमान् सुग्रीवो यत्र वानरः। रामं च लक्ष्मणं चैव दृष्ट्वा सुग्रीवमेव च समप्रतिष्ठां जगतीमाकाशान्निपपातः। स निपत्य महावीरः सर्वैस्तैः परिवारितः हरिर्दधिमुखः पालानां परमेश्वरः। स दीनवदनो भूत्वा कृत्वा शिरसि चाञ्जलिं सुग्रीवस्याशुतौ मूर्ध्ना चरणौ प्रत्यपीडयत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 62तमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।